of discipline, devotion and dedication. Every mudra has a meaning. Every expression tells a story. And every step reflects years of tradition. एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि एकदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय वातापि गणपतिं भजेऽहं वातापि गणपतिं भजेऽहं वातापि गणपतिं भजेऽहं वातापि गणपतिं भजेऽहं वारणास्यं वारणास्यं वरप्रदं श्रीवारणास्यं वरप्रदं श्रीवारणास्यं वरप्रदं श्रीवारणास्यं वरप्रदं श्रीवातापि गणपतिं भजे सेवितचरणं भूतभौतिक प्रपञ्चभरणं वीतरागिनं विनुतयोगिनं वीतरागिनं विनुतयोगिनं विश्वकारणं विघ्नवारणं वीतरागिनं विनुतयोगिनं विश्वकारणं विघ्नवारणं वीतरागिनं विनुतयोगिनं विश्वकारणं विघ्नवारणं वीतरागिनं विनुतयोगिनं विश्वकारणं विघ्नवारणं वादापि गणपतिं भजेऽहं वारणास्यं वरप्रदं श्रीवातापि गणपतिं भजे चत्वारि भागात्मकं पराति चत्वारि भागात्मकं प्रणवस्वरूप वक्रतुण्डं प्रणवस्वरूप वक्रतुण्डं प्रणवस्वरूप वक्रतुण्डं निरन्तरं निडिलचन्द्रखण्डं निजवामकरविधृतेषु दण्डं निरन्तरं निडिलचन्द्रखण्डं निजवामकरविधृतेषु दण्डं कराम्बुजभाषबीजापुरम् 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 कराम्बुजभाषबीजापुरं कलुषविदूरं भूताकारं कराम्बुजभाषबीजापुरम्
वीरापुरं कलुषविदूरं बोधाकारं हरादि गुरुगुहदोषितबिम्बं हंसध्वनिभूषितहेरम्बं हरादि गुरुगुहदोषितबिम्बं हंसध्वनिभूषितहेरम्बं वातापि गणपतिं भजेऽहं वारनास्यं वरप्रदं श्रीवातापि गणपतिं भजेऽहम् Education for life. Education system expounded by the Italian educationalist Dr. Maria Montessori, the most popular education system in US, UK, Canada and Middle East. We welcome you to be a part of this impeccable learning experience with Montessori Public School, Guntur. Montessori, మెరుగైన విద్యకు సారథి. Montessori, మీ పిల్లల భవితకు వారధి. Montessori English Medium School, 4th line Lakshmipuram and 1st line Shyamala Nagar, Guntur.